तद्वट्पुर्वितोपयोषं यदा वै सूर्योदयते अथ नक्षत्रं नैते यावते तत् सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावती कुर्वेत यत्कार्यं स्यात् तानि वत नक्षत्राणि यान्येव ते नक्षत्राणि तेषु कुर्वेत यत्कार्यं स्यात् ॐ पुण्याहं ये वकृत ॐ पुण्याहं भवन्तो ॐ पुण्याहं ये वन्देः मत्प्रभामहैः सोमं स्वस्य भुवनस्य हस्पतिः बृहस्पतिकं सर्वणं स्वस्य स्वस्य आदित्यातो भवन्तः आदित्यावदयनीयः पत्यये वेद स्वस्या प्रेन्ति पत्यां स्वस्तिध्यन्ते स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अष्टो देवावसभस्योऽन्यासः चतस्रो देवी अतरत्रविष्टाः एकपान्तोरसम्प्रस्तात् सम्मधुमामृतं स्वस्ति मह्यं सह कुटुम्बाय शुद्धि रुद्धिमप्रियाय कर्मणे महाजननमस्पूर्वाणाय आशीर्णकमपेक्षमाणाय आयुष्मदे स्वस्ति भवन्तु आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति एवं श्रीः हृत्यात्मा अवैनमतोपसद्य मित्रं देवं मित्रदेयं न अस्तु अनुराधानविशावर्धयन्तः शतं जीवेम शरदस्रवीराः त्रीणि वै देवानां वृद्धानि त्रीणि चन्दागंसि त्रीणि समनानि प्रिया इमे लोकाः हृद्यामेव तत्प्रिया येषु लोके वामदक्षं प्राप्य अखिलोत्तरगृहीत्वा वृत्तित्ववन्तो वृदन्तो वृद्ध्यतां वृद्ध्यसमृद्धेः उपासमानस्वस्य स्वस्तिपुण्याहसमृद्धिरस्तु ನಿಮ್ಮ ಗೋತ್ರ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳಿ इष्टगोत्राभिवृद्धिरस्तु सर्वे गोत्राभिवृद्धिरस्तु शांति पुष्टि तुष्टिञ्चास्तु शुभगं शुभमस्तु पुनरपि विश्वब्राह्मणेभ्यः शुभं भवतु सर्वसम्पदस्तु यद्युदकं निक्षिप्य बोल